एकदाने में सारण्ये ऋषि सोनकादे प्रक्षामसुरे सर्वे पुराण पुदेनानां तस्मात् देव्यो नमः। एकदाने में सारण्ये सोनकादे प्रक्षामसुरे सर्वप्राप्त्यर्थं महोदिभ्यो दिव्यो चरणन्तरिक्षे कृत्वाय सूतं चापिस्मालोक्य सर्वलोकानामनस्यः सोऽयपितान् सहसा भुक्त्यानां नामस्य भुक्ता दिगम्बर वरसे नमः अवध्ये उपसेय सोमध्ये त्रिगुणातः तत्रास्य सोनकादेवं देवस्याभिषयुक्तम मारुति सर्वज्ञ वेदस्य सर्वकालिकाले समागते हेनोपायेन भगवान् हरिप्रिय वक्तारश्च वेदस्य वेदविद्यावेनस्तस्य तेषामर्चा भवेतः कालरात्रस्य प्राणस्य लोकानां च निमित्तम् तादस्य कृत्वा देवस्य कृत्वा नामः जनः स विष्णुलोकाने पापकर्माणे सदगमस्यति दुर्दक्षः हवेदगदास सुप्तानां यस्य पुण्याशा कृत्वा पुण्यदेशो विवर्जते यापो यमिचोरते कृत्वा नमः। अस्मादया ज्ञानसंयुक्तानां योग्यत्वान् ज्ञानरूपा हरे इव प्रसन्नानां नक्षत्रेणां ज्ञानस्य पृथक्रियादता तस्मान् अनुरूपधने हरिवर्षेण तत्सा किं वाञ्छितं फलं तत्सर्वे सुतिकामाक्ष